नमो नमः। अहमस्मि चन्दिमः। भवन्तः जानन्ति किम् अहम् इदानीं कुत्र अस्मि इति? अहम् इदानीं संस्कृतसम्भाषणकेन्द्रस्थाने अस्मि श्रीलङ्कादेशायाम्। अस्मिन् देशे तादृशकेन्द्रस्थानम् एकम् एव अस्ति। अहं तत्र एव अस्मि। तत् कुत्र इति अहं वदामि चेत् अहं पूर्वे जालपुटमाध्यमेन एकः पाठमालां कृतवान्। तत् जयतुङ्गमहोदयः इति एकः महोदयः तत् चालयितवान्। सः तस्य गृहे तादृशकेन्द्रस्थानम् आरम्भं कृत्वा अस्ति। अहम् अद्य अत्र आगतवान्। मम सह बहु जनाः अत्र आगतवन्तः सन्ति इदानीं। ते अपि सम्यक्तया संस्कृतेन सम्भाषणं कुर्वन्ति, व्यवहारं कुर्वन्ति। संस्कृतमाध्यमेन तत् कार्यं चलति, चालयति। अतः तत् अतीव सुन्दरम्, अतीव मधुरम्। अहं निवर्तनं करोमि, भवन्तः अपि संस्कृतेन वक्तुं, श्रोतुं, अ, यदा भाषिताराः वक्तुमपि इच्छाः अपेक्षितः अपि अस्ति चेत् आगच्छतु। तस्य उत्तमस्थानम् अत्रैव, अन्य कुत्रापि न। बहु धन्यवादः।